श्री बगलामुखी कवचम् श्रुत्वा च बगला पूजाम् स्तोत्रम् चापि महेश्वरा इदानीं श्रोतुमिच्छामि कवचम् वद मे प्रभो वैरिनाशकरम् दिव्यम् सर्व अशुभविनाशनम् शुभदम् विस्मरणात् पुण्यम् त्राहि मां दुःखनाशनम् श्रीभैरव उवाच कवचम् शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजम् ऐं कीलकम् पुरुषार्थ चतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदयैकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी तदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखे उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तके श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाधारणादस्य भोजनाद् वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठित्वा पाठयेत् यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी तदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखे उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तके श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य भोजनाद् वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठित्वा पाठयेत् यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती श्री बगलामुखी कवचम् श्रुत्वा च बगला पूजाम् स्तोत्रम् चापि महेश्वरा इदानीं श्रोतुमिच्छामि कवचम् वद मे प्रभो वैरिनाशकरम् दिव्यम् सर्व अशुभविनाशनम् शुभदम् विस्मरणात् पुण्यम् त्राहि मां दुःखनाशनम् श्रीभैरव उवाच कवचम् शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजम् ऐं कीलकम् पुरुषार्थ चतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदयैकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी तदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखे उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा
गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तके श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य भोजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखे पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठित्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती ॐ ह्रीं ॐ मे ललाटे च बगलावैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखे उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तके श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य भोजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखे पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठित्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती श्रीबगलामुखी कवचम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्व अशुभविनाशनं शुभदं विस्मरणात् पुण्यं त्राहि मां दुःखनाशनं श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत् ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदयैकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखे उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तके श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य भोजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखे पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठित्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती ॐ ह्रीं ॐ मे ललाटे च
बगलावैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगलादेव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य भोजनात् वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती श्री बगलामुखी कवचम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्व अशुभविनाशनं शुभदं विस्मरणात् पुण्यं त्राहि मां दुःखनाशनम् श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत् ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजम् ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदयैकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगलादेव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य भोजनात् वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठित्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगलादेव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य भोजनात् वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः
वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत् यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्रीबगलामुखी कवचम् श्रुत्वा च बगला पूजाम् स्तोत्रम् चापि महेश्वरा इदानीं श्रोतुमिच्छामि कवचम् वद मे प्रभो वैरिनाशकरम् दिव्यम् सर्व अशुभविनाशनम् शुभदम् विस्मरणात् पुण्यम् त्राहि मां दुःखनाशनम्। श्रीभैरव उवाच कवचम् शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्रीबगलामुखी कवचस्य नारद ऋषिर् अनुष्टुप् छन्दः श्रीबगलामुखी देवता लं बीजम् ऐं कीलकम् पुरुषार्थ चतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदयैकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी तदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखे उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तके श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकम् पठनाधारणादस्य भोजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठित्वा पाठयेत् यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी तदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखे उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तके श्रीविद्या समयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगला देव्याः कवचं मनमुखोदितं नैव देयममुख्याय सर्वसिद्धिप्रदायकम् पठनाद्धारणादस्य भोजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत् यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती।